श्रीमन्नारायणीयं दशकं 75 प्रातः सन्त्रस्तभोज क्षितिपतिवचसा प्रस्तुते मल्लतूर्ये सङ्घे राज्ञाञ्च मञ्चान् अभिययुषि गते नन्दगोपेऽपि हर्म्यम् कंसे सौधादिरूढे त्वमपि सहबल सानुगच्चारुवेशो रङ्गद्वारं गतो भू कुपितकुवलया पीडनाघावलीडम् पापिष्टापेहि मार्गात् धृतमिति वचसा निष्ठुरक्रुद्धबुद्धेः अम्बष्टस्य प्रेणो तादधिकजवजुषा हस्तिना गृह्यमानः केलीमुक्तोऽथ गोपी कुचकलशशिरस्पर्धिनं कुम्भमस्य व्याहत्यालीयतास्त्वं चरणभुवि पुनर्निर्गतो वल्गुहासि हस्तप्राप्योऽप्यगम्यो झटिति मुनिजन एव धावन् गजेन्द्रं क्रीडन्नापत्य भूमौ पुनरभिपततस्तस्य दन्तं सजीवं मूलाधुन्मूल्य तन्मूलगमहितमहा मौक्तिकान् याद्ममित्रे प्रादासंहारमेभिर्ललितविरचितं राधिकायै दिशेति गृह्णानं दन्तमंसे युतमतहलिना रङ्गमङ्गाविचन्तं त्वां मङ्गल्याङ्गभङ्गी रभसहृतमनो लोचना वीक्ष्य लोका हंहो धन्योऽनुनन्दो नहि पशुपालाङ्घणो यशोदा नो धन्ये क्षणास्मस्त्रिजगति वयं एवेति सर्वे शशंसु पूर्णं ब्रह्मैव साक्षान् निरवधि परमानन्द सान्द्र प्रकाशं गोपेषु त्वं व्यलासीर्न खलु बहुजनैस्तावधावेदितो भू दृष्ट्वा तत्त्वां तदेधं प्रथममुपगते पुण्यकाले जनौगाः पूर्णानन्दा विपापास् सरसमपि जगुस्त्वत्कृतानि स्मृतानि चानूरो मल्लवीरः तदनु नृपगिरा मुष्टिको मुष्टिशाली त्वां रामाञ्चाभिपेधे झटितिमितो मुष्टिपातातिरूक्षम् उत्पातापातनाकर्षण विविधरणान् यासतां तत्र चित्रं भृत्यो प्रागेव मल्ल प्रभुरगमदयं भूरिशो बन्धमोक्षान् हादिक्कष्टं कुमारौ सुललितवपुषौ मल्लवीरौ कठोरौ न द्रक्ष्यामो व्रजामः त्वरितमिति जने भाषमाने तदानीं चानूरं तं गरोद्ब्राह्मणविगलदसुं पोतयामासितोर्व्यां पिष्टो भून्मुष्टिकोऽपि धृतमतहलिना नष्टशिष्टैर्दधावे कंसः संवार्य तूर्यं कलमतिरविधन् कार्यमार्यान् पितृंस्तान् आहन्तुं व्याप्तमूर्तेस्तव च समसिषद् दूरमुत्सारणाय हृष्टो दुष्टोक्ति विस्त्वं गरुड इव गिरिं मञ्चन्नुतञ्चत् खड्गव्यावल्गदुस्सङ्ग्रहमपि च हठात् प्राग्रहीरौग्रसेनिम् सद्यो निष्पिष्टसन्धिं भुवि नरपतिमाभात्य तस्योपरिष्टात् त्वय्यापात्ये तथैव त्वदुपरिपतिता नागिनां पुष्पवृष्टिः किं ब्रूमस्तदानीं सततमपि भिया
त्वद्गदात्मा सबेजे सायुज्यं त्वत्पदोत्था परमपरमियं वासना कालनेमे तद्भ्रातॄनष्टभिष्ट्वा धृतमतपितरौ सन्नमन्नुग्रसेनं कृत्वा राजानमुच्चैर्यदुकुलमखिलं मोदयन् कामदानैः भक्तानामुत्तमञ्चोद्धवममरगुरो राप्तनीतिं सकायं लब्ध्वा तुष्टो नगर्यां पवनपुरपते रुन्दिमे सर्वरोगान् శ్రీ హరయే నమః. శ్రీ పొన్ను గురువాయూరప్పనే శరణం. శ్రీ చోటానికరి భగవతి అమ్మయే శరణం. ఆనంద చిన్మయనే శరణం. నారాయణ అఖిల గురు భగవన్నమస్తే. సర్వత్ర గోవిందనామ సంకీర్తనం. గోవింద గోవింద.